नमस्ते। एकां कथां शृणुमः। एकस्मिन् ग्रामे कश्चन वृद्धः वनमार्गात् अगच्छत्। यदा सः मार्गे श्रान्तः तदा एकस्य वृक्षस्य अधः छायायाम् उपविष्टः आसीत्। तस्मिन् वृक्षे बहूनि फलानि, बहवः वानराः च अभवन्। सः यद्यपि वृक्षमारुह्य फलानि स्वीकर्तुं समर्थः तथापि वानरेभ्यः भयात् आरोहणं न कृतवान्। अतः सः तानि फलानि स्वीकर्तुम् उपायम् अचिन्तयत्। वृद्धः यत्र उपविष्टः तत्र शिलाखण्डाः अभवन्। ततः शिलाखण्डैः सः वानरान् अताडयत्। यदा वृद्धः वानरान् अताडयत् तदा एव क्रुद्धाः वानराः अपि वृक्षस्य फलैः वृद्धम् अताडयत्। तानि फलानि स्वीकृत्य वृद्धः सन्तुष्टः अगच्छत्। धन्यवादः।